सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। समानवृत्तिकौ आवां भ्रातरौ। ईश्वरचंद्र विद्यासागरः महाविद्वान् परमदयालुः च। कदाचित् सः महाविद्यालयं गच्छन् आसीत्। तदा मार्गपार्श्वे शयानः कश्चन तेन दृष्टः। तस्य मुखात् वेदनाजनितः क्षीणध्वनिः निर्गच्छति स्म। तस्य पार्श्वे सम्मार्जन्यादयः पतिताः आसन्। दर्शनमात्रेण ईश्वरचन्द्रः अवगतवान् यत् एषः स्वच्छताकर्मकरः इति। तस्य वस्त्रादिकं मलिनम् आसीत्। शरीरात् दुर्गन्धः अपि निर्गच्छति स्म। तथापि ईश्वरचन्द्रः तस्य समीपम् आगच्छत्। कारणं प्रष्टुं तस्य शरीरं स्पृष्ट्वा भोः इति सम्बोधयत् च। किन्तु पतितस्य मुखात् किमपि वचनं न निर्गतम्, यतः सः कथनस्थितौ न आसीत् एव। किन्तु यदा शरीरं स्पृष्टं तदा ईश्वरचन्द्रेण ज्ञातं यत् एषः महता ज्वरेण पीडितः अस्ति इति। ईश्वरचन्द्रः झटिति तं स्कन्धे आरोप्य गृहं नीतवान्। शय्यायां शाययित्वा वैद्यम् आनाय्य तेन चिकित्सा कारिता। तस्य शरीरस्य मार्जनं, वस्त्रपरिवर्तनम् इत्यादिकं च तेन स्वयम् एव कृतम्। एतया शुश्रूषया सह अस्वस्थः जनः 2-3 दिनाभ्यन्तरे ज्वरात् मुक्तः जातः। किन्तु शरीरदौर्बल्यं तं बाधते स्म। अतः ईश्वरचन्द्रः तम् अवदत्, भवान् इतोपि कानिचन दिनानि मम गृहे एव तिष्ठेत् इति। तस्य एतादृशं व्यवहारजातं दृष्ट्वा कश्चिन् बन्धुः तम् अपृच्छत्, किं भवान् एतं जानाति? एषः कः? किम् एषः भवतः बन्धुः इति। तदा ईश्वरचन्द्रः अवदत्, आम्, एषः मम बन्धुः एव। आवयोः समानावृत्तिः। मया ज्ञानसाहाय्येन अन्तरङ्गस्य स्वच्छता क्रियते। एषः सम्मार्जन्यादिना बाह्यस्वच्छतां करोति। अतः आवां समानवृत्तिकौ स्वः। अतः एषः अस्ति मम भ्राता इति। कटे शयनः सः अस्वस्थः ईश्वरचन्द्रस्य एतत् वचनं श्रुत्वा आश्चर्येण स्तब्धः अभवत्। तस्य नेत्राभ्याम् अश्रूणि निर्गतानि।